वीणा त्वं किं करोति? अहं कथा पठामि। किं पठामि? अहं सत्यवादनं कथा पठामि। एतत् सारः अस्ति केवलं सत्यवादनं शिष्यति। अहं कदापि मिथ्या न वदामि। मम जीवने कदाचित् न। खरं? गतसप्ताहे त्वम् आवदः मम चाचा अन्तरिक्ष गच्छति। किं तत् सत्यमासीत्? सः खगोलछायाचित्रकारः, अतः तात्विकरूपेण सः अन्तरिक्षं गच्छति। वा, तर्हि तव चाचः नासा संस्थाय कार्यं करोति किल? गौरी, या त्वम् अवदः अहं स्वयं रक्षामि इति कथं सत्यं? मम जङ्गमयन्त्रं सिंहस्य भित्तिपत्रे अस्ति। अहं तत् रक्षितवती, पश्य। महाकथायाः कित्वा अस्ति? क्रीडां कुर्व, सत्यं वा असत्यं वा? अहं प्रत्येकं उत्तरं ताडत् दास्यामि। प्रश्नस्य सत्यता परीक्षां कुर्मः। किं त्वं सत्यमेव चतुरङ्गाया स्पर्धाया विजयं प्राप्तवती? मम चतुर्वर्षीया भगिनी सह सा अश्रूणि मुञ्चति, किन्तु विजया तु विजया भव। हे कन्या, किमेतत् हास्यं? गौरी कथयति यत् सा कदापि मिथ्या न वदति, किन्तु सा महान्तकथा वदति। पश्य गौरी, अर्धसत्यं सत्यं न भवति। यथा अर्धसेतु सर्वं कुतः अपि न नयति। अहं सत्यम् उपहासवस्तुं कृतवती, क्षम्यताम्। हास्यं मिथ्यया लभ्यते, किन्तु सम्माननीय सत्येन एव। सत्यं जयति, असत्यं न कदापि।